राघवसुते आञ्जनेयार्चितं जानकीरञ्जनं भञ्जनारातिवृन्दारकञ्चाकिलं कञ्जनानान्तकद्योतकञ्चारकं गञ्जनाखण्डलं कञ्जनाक्षं भजे कुञ्जरास्यार्चितं कञ्जजेन स्तुतं पिञ्जरध्वं सक्कज्वारजारादितं कुञ्जजगज्जात कञ्जागजाङ्गप्रदं मञ्जुलस्मेर सम्पन्नवक्त्रं भजे बालदूर्वादलश्यामलश्रीतनुं विक्रमेणव भग्नत्रिशूलीधनुं तारकब्रह्मनामद्विवर्णीमनुं चिन्तयाम्येकतारिन्तनुभूधनुं कोशलेशात्मजानन्दनं चन्दना नन्ददिक्स्यन्दनं वन्दनानन्दितं क्रन्दनन्दोलितामर्त्यसानन्ददं मारुतिस्यन्दनं रामचन्द्रं भजे बीदरन्तारकं हन्तु दूषिखरं चिन्तिताग्र्यशनिकालकूटिगरं यक्षरूपे हरामर्त्यभज्वरं हत्रियामाचरं नौमि सीतावरं शत्रुह्यत्सोदरं लग्नसीतादरं पाणवैरिन् सुपर्वाणभेदिन् शरं रावणत्रस्तसंसारशङ्काहरं वन्दितेन् रामरं नौमि स्वामिन्नरम्.